Namaskaram, welcome to Sahasrara Divine Rituals. Today we are going to perform the Panchami special Sri Mahavaragi Abhisheka and Moolamandira Japa. We are going to start with Mahaganapati Puja, then Puja Sankalpa, then Punyavachana and Varagi Abhisheka, and finally Moolamandira Japa and Prasada. Now our group will start with Mahaganapati Puja. ओम श्री महागणपतये नमः। शुक्लांबरधरं विष्णुं श्रीवरणं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम भूः होमोपात्तसमस्ते दुर्दक्षयद्वाराशिवरणेश्वरप्रीत्यर्थं तदेव लग्नं सुदिनं तदेवाधाराफलं चन्द्रफलं तदेवा विद्याफलं देवफलं तदेवा लक्ष्मीपते देवानीपते ते गौरीपतेश्च अंग्रेजिकं स्वरांगऋष्यवानस्य कर्मणः आरम्भात् पूर्तिकालपर्यन्तं निर्विघ्नेन व्रजमाप्यत्वमादौ विघ्नेश्वरपूजां करिष्ये विघ्नेश्वरपूजां अक्षतान्निरस्यामौ पुष्पस्यां तीर्थपात्रे गन्धपुष्पाक्षदेवलं कृत्य गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। ॐ तीर्थदेवतां नमः। सुधादेव्यै उत्तमे सर्वसिद्धिः धर्मश्चण्डिप्रचोदयादिगरतस्य मुखे उत्तमसन्देहत्रितमाश्रितः मूले तस्य ब्रह्मा मध्ये मातृगुणाश्रिताः अन्तोसागरादिकुलेन्द्रश्रीपादीश्वरा निर्वेदोऽभिगुणानां देवी पूजार्थं दुर्गक्षयकारका गङ्गे जयमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। तच्चभिः पूजाद्रव्याणि चप्रोक्षपूजामन्त्रं चप्रोक्षदेवतां प्रोक्षस्वात्मानं प्रोक्ष्ये सर्वं शुचिः। ॐ तच्चभिः गणपतिं भूर्भुवस्वः सम्प्रोक्ष्यामि। ॐ गणानां त्वा गणपतिं हवामहे। गणानां त्वा गणपतिं हवामहे कविं कवीनां भवश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा शृण्वन्नोतिविश्रेतसागरं तत्पुरुषाय विद्महे करदुन्धाय धीमहि तन्नो प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरदसर्वजन्मशमाय स्वाहा। पूर्वोऽस्मस्मिन् बिम्बे महागणपतिं ध्यायामि महागणपतिम् आवाहयामि। ॐ तं गणपतये नमः। आसनार्थमक्षतां समर्पयामि। पादयोः पाद्यं समर्पयामि गं गणपतये नमस्तयोर्तिं समर्पयामि गं गणपतये नमाचमनीयं समर्पयामि गं गणपतये नमोदुर्गं समर्पयामि गं गणपतये नमः। शुद्धोदकस्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि स्त्रीणोत्तरीयाभरणार्थे अक्षतां समर्पयामि गं गणपतये नमः। दिव्यवर्णगन्धान्तारजामि गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि मङ्गलाक्षतां समर्पयामि पुष्पमालां समर्पयामि पुत्रीः सम्पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ बालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्बाय नमः। ॐ स्कन्धपूर्वजाय नमः। सिद्धिविनायकस्वामिने नमो नमः। नानाविधपरिमलपत्रपुष्पाणि पूजां समर्पयामि धूपदीपनैवेद्यादिनादाद्य। प्रशान्तं
Please take the Karpura Arati. योपामुष्पं वेधा पुष्पवान् प्रजावाहन् पुष्पवान् भवति चन्द्रमावाहामुष्पं पुष्पवान् प्रजावाहन् पुष्पवान् भवति एवं वेधा योपामयदरं वेधा यदनवान् भवति अन्तर्पुष्पाञ्जलिं समर्पयामि प्रार्थ्य अकरदं प्रमहागाय सूर्यकोटिसमप्रभा अविघ्नं गुरु मे देव सर्वकारजय सर्वदा गणपति कलंकिடும் கல்விதி கணபதி என்றிட காரணம் கைதுடும் கணபதி என்றிட கரும்பும் மாதலால் கணபதி என்றிட கவலைகள் தீருமே மகாகணபதியே நமः அனந்த கோடி பிரார்த்தனை தட்சிண நமஸ்கார புஷ்பாஞ்சலிம் சமர்ப்பயாமி சத்திர சாமராஜமுஸ்தோபச்சாரார்த்தேக்ஷதாம் சமர்ப்பயாமி நஜாபுஜா மகாகணபதி प्रीयताम् पुनरक्षदानाथाय गुट्टनं कृत्वा शुक्लां वरदरं श्रीवरणं जलप्रजं प्रसन्नवदनं ध्यायेत् सर्वज्ञो प्रजान्तये ॐ भूः नमो भारतनमस्ते दुर्दक्षिद्वाराशिपरमेश्वर आज्ञया परमेश्वर प्रवृत्तं शुभाभ्यां स्वेदने शोभने भूत्याद्य ब्रह्मणः द्वितीयपरार्थे श्वेतपराः कल्पे वैवस्वतमन्वन्तरट्टां चेतमे ऋषिदेवमे पादेयं मूर्तिमे भारतवर्षे वरदखण्डे मे लोकदक्षिणे पार्श्वे शकाब्दे स्मर्तवाणे व्यवहारिके पूर्वासक्ति संवत्सराणां मध्ये स्वस्तिश्रीवेङ्कटकरे विश्वासनां संवत्सरे उत्तराधने श्रीहृदो मीनमासे कृष्णपक्षे वेङ्कटपञ्चम्यां सुमतितो वासरः वासरस्तु अद्य सोमवासरयुक्तायाम् अनुराधानक्षत्रयुक्तायां शुभयोगशुभकरणे पुंसत्गुणसकलचरणयुक्तायाम् अस्यां वर्तमानायां पञ्चम्यां स्वतु मोहपात्रसमस्तदक्षिद्वाराशिपरमेश्वरप्रीत्यर्थम् Now we are going to perform Puja Sankalpa for our devotee. Manikandan and family. Revati Natchatram Meenarasi Manikandan. Janma Natchatram Janmarasi Mari Selvi. Anusha Natchatram Virchika Rasi Suman. अस्य जवानस्य सकुटुम्बस्य Rajesh Kumar and family. Vishakha Natchatram Tula Rasi Rajesh Kumar. अस्य जवानस्य सकुटुम्बस्य Rajini and family. Vishakha Natchatram Tula Rasi Rajini. अस्य जवानस्य सकुटुम्बस्य Suresh and family. Janma Natchatram Janmarasi Suresh. अस्य जवानस्य सकुटुम्बस्य Ramachandran and family. Kaushik Gotram Pusa Natchatram Chakragrasi Ramachandran. अस्य जवानस्य सकुटुम्बस्य Venkatesh and family. Kritika Natchatram Vrishabharasi Venkatesh. अस्य जवानस्य सकुटुम्बस्य अपूर्णे नक्षत्रे कण्ठरासुस्वं लोकेशनामदेयस्य सर्वनक्षत्रकुम्भरासु जातं सुजन्नामधेयं जन्मनक्षत्रे जन्मरासु जातं नामनक्षत्रे नामरासु जातं सहस्राराढ्यं नाम्नालिङ्गितमस्य यज्ञशालायां सर्वेषां भक्तमहातराणां सकुटुम्बानां क्षेमस्थैर्यदीर्घसौर्यवीर्यविषयकभजभाग्यायुवारोग्यानन्द ऐश्वर्याणाम् अभिवृद्ध्यर्थं रोगतिरगात्रदास्त्यर्थं श्रीमते महावाराह्यम्बिकायाः परिपूर्णकृपाकटाक्षुद्धं कृपाकटाक्षप्रसादेन सर्वेषाम् इतः पूर्वं कृतानां इदानीं यजमानां इतः परं करिष्यमाणानां समस्तकार्येषु निर्विघ्नता सिद्ध्यर्थं कार्येषु सर्वत्र सर्वदा सर्वदा अनुकूलवरप्रसादसिद्ध्यर्थं समस्तरूपेण अंतर्दृष्टि भेददृष्टि हितदृष्टि ऐतदृष्टि नेत्रदृष्टि अनुकूलदृष्टि प्रतिकूलदृष्टि कुटुम्बदृष्टि व्यापारदृष्टि बन्धुजनदृष्टि वाग्दृष्टि वरदृष्टि राजदृष्टि मित्रदृष्टि शत्रुदृष्टि दृष्टिदृष्टि इत्यासकदृष्टिबाधा दृष्टि उपद्रवानां यदक्षरेण निवारणफलसिद्ध्यर्थं समस्तरूपेण अन्तश्चत्रु बहिश्चत्रु हितशत्रु अहितशत्रु नैत्रशत्रु अनुकूलशत्रु प्रतिकूलशत्रुवादि सकलशत्रुबाधा निवारणार्थं समस्तरूपेण परमन्त्र परतन्त्र पदयन्त्र परविद्यानां चेतनार्थम् आत्ममन्त्र आत्मतन्त्र आत्मयन्त्र आत्मपूजानां परितप्राप्त्यर्थं तत्फलितेन भक्तजनस्य स्वीकरणप्राप्त्यर्थं शरीरे सम्भूत सकलविध व्याधिबाधा निवारणार्थम् अरोगदीर्घात्रदीर्घ आयुष्यप्राप्त्यर्थं शुभङ्करीणां दीर्घ सौमङ्गल्यवाप्तिसिद्ध्यर्थं सर्वेषां विद्यार्थीनां धर्ममार्गेण सरस्वतीकटाक्षसकलविद्यापारङ्गत्यसिद्ध्यर्थं समस्ते मङ्गलावाप्तिसिद्ध्यर्थं सर्वेषां युवजुवतीनां सिद्धकालसत्कालविवाहप्राप्तिसिद्ध्यर्थं सर्वेषां उद्योगस्थानानाम् अत्युन्नतप्राप्तिसिद्ध्यर्थं सर्वेषां व्यापारीणां च व्यापारमार्गेण कोटिकोटिलाभकरप्राप्त्यर्थं सर्वेषां दम्पत्योः अन्योन्यैक्यप्राप्त्यर्थं
अप्राप्तलक्ष्मी निवारणार्थं प्राप्तलक्ष्मी धर्ममार्गणिसरकालं रक्षणार्थं श्रीरामहाराज्यंबिका परिपूर्ण प्रसादेन भविष्यत्काले सकलकष्टनष्टादीनां निवृत्तिद्वारा सदा संतोषकर सकल सौभाग्यकर सकल संपत्कर सकल श्रेयस्कर प्राप्ति द्वारा पंचम्यां पुण्यकाल सागंतरीयसेड अभिषेक आराधनं सद्य करिष्ये तदङ्गमात्रस्थल भुजोगम सुत्यत्व शुद्धि पुण्यः वाचनं च करिष्ये अक्षतानि रस्यावौपस्त्रस्य गणानाहं त्वा गणपतिं हवामहे कविं कवीनां त्वमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानुशन्वन्नोदिविश्वेतसमाधानम् अस्मिन् अस्माद् महागणपतिं यदा सुमदास्तां दृष्टावजामि स्वपरार्थे क्षेमाय पुनरागमनाय च ॐ क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागं शतवशप्रशस्ता तौ देवेभ्यः दीर्घमायुः अभीष्टवरमहागणपतिप्रसादफलसिद्धिरस्तु. Please take the Mahaganapati Prasada. अस्मिन् तीर्थपात्रे गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु. ॐ तीर्थदेवतां भ्यो नमो नमः. समस्तोपचारान् समर्पयामि. कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्तस्थो ब्रह्मा मध्ये मातृगणाश्रितः वृक्षो सागरः सर्वे शब्दद्वीपा सुन्दरा ऋग्वेदोऽधिगचतुर्वेदो सामवेदोऽप्यदर्वणः अङ्कैश्च सीता सर्वे गणसान्तसमाश्रिताः आजान्तदेव देवी पूजार्थं दुर्दक्षेकारकाः. ॐ नरिस्तोत्रं प्रवक्ष्यामि सर्वपापविनाशिनीं भागीरथी वाराणसी रमणाश्री सरस्वती मल्गुणी स्वर्णपुष्पराजनन्दता कण्टकीर्ता गजा प्रजाकाशरजोतिर्वेणी मतिकर्णिका कृष्णवेणिभि गणपति गोदरी बाबरासी अविनाशी अयोध्या गंगा गंगापुत्रावरावः कावेरी सिन्धु कपिला ताम्रवर्णी हरिमुखा कुमुद्वती हेमवती शैवा लुतमाला हरिमुखा वंशरीकवती शैवा सीतालकरन्धिनी सिद्धात्री श्रीसंहात्री पुण्डरीकसमुद्भवां स्वामी पुष्करणी शैव नित्यपुष्करणी तथा चन्द्रपुष्करणी शैव हेमपुष्करणी तथा कालेश्वरी वेगवतीं गोमुखं गोमतीरथिं गोमोदकीं कुरुक्षेत्रं बद्री भारती तथा सालग्रामं श्रीतारं नरनारायणाश्रमं वृन्दावनं च मधुरा हरिद्वारं च गोकुलं कनकाचलं च कैलासं निजं चक्रवालकं क्रमं च पादं वेदपादं नन्दिवादं च सन्नतिमहोबलं च गन्नाथं वेङ्कटगिरिशन्नतिमयोध्यासे रुद्राश्रीकृष्णवरङ्गमञ्जलं श्रीकाकुलं च श्रीपूर्णं पाण्डुरङ्गं कविस्तं पुष्पाकारं तथा काञ्चरणं दञ्जनाक्षरं पञ्चक्षेत्रमस्ति गिरिं श्वेताद्रडवाचलमवन्तीं नगरीं माजा श्रीशैलं कुम्भकोणकं क्षीराब्दुल्पदक्षं च दक्षिणं तारकी तथा सुब्रह्मण्यं विरूपाक्षं रुद्रपादांशुनं ब्रह्मकुम्भादीनं कालहस्तिं महागणपतिं कन्याकुमारीं काश्मीरं चित्रकूटकं वेदानं जलं भवति माधुरदर्शकं साजावनं च श्रीवाञ्चं श्रीनिवासं निवासिनं आदिराजकर्तुं कालमेकं सुगन्धरं हालास्यनगरीं दट्टवादिवाविमोचनं ब्रह्मोपेन्द्रगिरिं चैव गोपदी वैष्णवीं तथा नारदीयं तं स्तोत्रं वै स्तोत्राणि जीवकः प्रातःकाले पुण्यनित्यं पूजा विजयकाले शेषतः कोटिजन्मकृतं पापं विष्णुशिवसायुज्यमाप्नुयात् पूर्वे गङ्गापुण्यनित्यं दक्षिणे वनाथमश्वरमदा नित्यं तरे जलयुताग्नेयाङ्कापुरवर्णीशनैवेद्यां सरस्वती आयं यां गङ्गभद्रा च ईशान्यां कण्टकी तथा मध्ये कावेरी कापुरोक्तं शाणद्याद्याचरेत् कावेरी गङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी महानद्या गङ्गा प्रकीर्तिताः वर्णाजमः सकलाराधनीश्वरशिवं दत्तवैः देवी बिम्बं प्रोक्ष्य पूजाद्रव्यान् च अभिषेकद्रव्यान् च प्रोक्ष्य स्मात्पानं प्रोक्ष्य सर्वं शुचिः. पूर्णानुगृहेण च अभिषेकप्रारम्भः. ॐ गणानाहं त्वा गणपतिं हवामहे कविं कवीनां उपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्वन्वन्नो
सर्वदुष्टप्रदुष्टानां सर्वेषां गुरुगुरोशीकरं दृश्यम् ऐं ग्लौं टः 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 हुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं नमः वन्दे वन्दे नमः वन्दे वन्दे नमः वन्दे मोहि नमः वन्दे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर् मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयिङ्ग्लौं टः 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 पुंस्त्राय फट् ॐ ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं यन्ते यन्ते नमः वन्दे वन्दे नमः यन्ते यन्ते नमः मोहे नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर् मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयिङ्ग्लौं टः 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 पुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः वन्दे वन्दे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर् मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयि ग्लौं टः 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 पुंस्त्राय फट् ॐ ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः वन्दे वन्दे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर् मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयि ग्लौं टः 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 पुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः वन्दे वन्दे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्गदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयि ग्लौं टः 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 पुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः वन्दे वन्दे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर् मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयि ग्लौं टः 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 पुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः जम्भे जम्भे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर् मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयि ग्लौं टः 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 पुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः वन्दे वन्दे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर् मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयि ग्लौं टः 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 पुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः वन्दे वन्दे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्गदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यमयि ग्लौं टः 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 पुंस्त्राय फट् ॐ ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे नमः वन्दे वन्दे नमः जम्भे जम्भे नमः मोहे मोहि नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुगगदित्वास्तम्भनं गुरुगुरोशीघ्रं दृश्यम् ऐं ग्लौं टः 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 पुंस्त्राय फट् ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताय वार्ताय वाराहि वाराहि वराहं वराहं वन्दे वन्दे
वाक्चित्तचक्षुः जगदित्वा स्तम्भरं गुरुगुरु शीघ्रं दृश्यमयं ग्लौं टः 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 ॐ स्त्राजपट् ॐ ऐं ग्लौं ऐं नमो भगवती वाराहि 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 वराहं वराहं किं अन्धे अन्धे नमः रुन्धे रुन्धे नमः रुन्धे रुन्धे नमः मोहे मोहे नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्रं स्तम्भरं गुरुगुरु शीघ्रं दृश्यमयं ग्लौं टः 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 ॐ स्त्राजपट् ॐ ऐं नमो भगवती वाराहि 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 वराहं वराहं अन्धे अन्धे नमः रुन्धे रुन्धे नमः रुन्धे रुन्धे नमः मोहे मोहे नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्गदित्वा स्तम्भरं गुरुगुरु शीघ्रं दृश्यमयं ग्लौं टः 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 ॐ स्त्राजपट् ॐ ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहं वराहं अन्धे अन्धे नमः रुन्धे रुन्धे नमः रुन्धे रुन्धे नमः मोहे मोहे नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्गदित्वा स्तम्भरं गुरुगुरु शीघ्रं दृश्यमयं ग्लौं टः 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 ॐ स्त्राजपट् ॐ ऐं ग्लौं भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहं वराहं रुन्धे रुन्धे नमः रुन्धे रुन्धे नमः रुन्धे रुन्धे नमः मोहे मोहे नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्गदित्वा स्तम्भरं गुरुगुरु शीघ्रं दृश्यमयं ग्लौं टः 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 ॐ स्त्राजपट् ॐ ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहं वराहं नमः रुन्धे रुन्धे नमः रुन्धे रुन्धे नमः मोहे मोहे नमः स्तम्भे स्तम्भे नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्गदित्वा स्तम्भरं गुरुगुरु शीघ्रं दृश्यं ऐं ग्लौं चक्रमे त्रयधानुदेवतं समूढमस्य बाहुं स्वरे ॐ गुरुचरणारन्दाभ्यां नमः ॐ विजरणादेवीं वं प्रोक्ष्य श्रीं ह्रीं क्लीं महां लोकाद्रमकालाग्निरुद्राय मम मूलप्रकृतिर्मादारकृतिर्मादिगुरुर्मादिर्मानन्दाय मम वराहादिर्मः अमृतारणवादिर्मरत्नद्वीपाय मम हेमकरजैर्मनन्तरं ध्यानाय मम विपुत्राय मम नवत्नमण्डपाय मम सर्ववेदिकाजीवः
नवरत्न सिंहासनाधिरमा धर्माधिरमा अनाधिरमा वैराग्याधिरमा ईश्वर्याधिरमा धर्माधिरमा ज्ञानाधिरमा अवैराग्याधिरमा अनैश्वर्याधिरमा सत्त्वाधिरमा रजसेधिरमा तपसेधिरमा मायाधिरमा विद्याधिरमा अनन्ताधिरमा अप्नाधिरमा आनन्दगन्धाधिरमा सम्पन्नालाधिरमा विद्मज्योतिरेभ्योऽधिरमा विद्मज्यकेसरेभ्योऽधिरमा मञ्जासत्वर्णगन्धिकाधिरमा अमृतमन्त्राधिरमा ओं सूर्यमन्त्राधिरमा ओं सोममन्त्राधिरमा आत्मनेर्मा मन्त्रात्मनेर्मा ओं परमात्मनेर्मा हरिं ज्ञानात्मनेर्मा ज्ञानदत्वात्मने नमः मायादत्वात्मने नमः विद्यादत्वात्मने नमः कलादत्वात्मने नमः वरदत्वात्मने नमः एवं विडपङ्कजाजी नमः ओं रामजी महेश्वरी उमाजी विष्णुजी वारागी दामिताय महालक्ष्मी नमः तन्मध्ये श्री महावारागी संयोग योग विलासनाय संपूज्य तन्मध्ये देवीं ध्यायेत् ओं नमो देवी महादेवी शिवाजी शरदन्नमः नमो प्रकृति भद्राजी निगदां प्रणतास्मतः महावाराह्य अमृतचैतन्यमूर्तिं कल्पयामि नमः ओं जातवे श्रेयसुनवां सोमराजी यतोनतः दिवेतः सनप्रविडते दुर्गान् विश्वा नावेव सिन्धुं दुरिधात्यग्निः इन्द्रियाणां दृष्टात्रिभूतानां चागिलेविजापुकेशतं तस्यै व्याप्तिदेवी नमो नमः ओं महावत्वानन्दस्ते कारणानन्दविग्रहे सर्वभूतहिते मातः ऐह्यै परमेश्वरी ऐह्यै देवदेवेशि त्रिपुरदेवपूजिते परामृतप्रिये विक्रम सान्निध्यं गुरुसिद्धिते देवेशि भक्तसुलभे सर्वाभरणसन्धिते यावत् त्वां भविष्यामि तावत् त्वं सुस्थिरा भवः बिन्दुपीडकते निर्विशेषब्रह्मात्मकश्रीमत्कामेश्वरान्धे महावाराशिम्बिकां ध्यायामि आवाहयामि ओं ऐं क्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहं किवराहं केन्देन्द्रि नमः रुञ्जेन्द्रि नमः जुम्बे जुम्बिरि नमः मोहे मोहि नमः स्तम्भे स्तम्भिरि नमः सर्वदृष्टप्रदृष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखदिक्पास्तम्भनं गुरुशीघ्रमस्य मयं क्लौं टहा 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 हुंस्त्राजभट् महावाराकिम्बाय आवाहयामि ओं अस्मिन् गृहे आवाहि आं ह्रीं क्रों क्रों ह्रीं आं यराळवशसहं हंसस्वहं सहं हंसः आं यं रं लं वं सं शं संहं लं क्षम् अस्मिन् बिम्बे महावाराहि प्राणा इह प्राणाः मूर्तव्यवस्थितः सर्वेन्द्रियाणि वाङ्मनः तत्चक्षुश्रोत्रजिह्वाघ्राणवाक्पाणिपातपादिपुस्तानि प्राणोभानव्यानोदानसमानाः यही वागत्य स्वस्ति सुमण्डलं दट्टन्त स्वाहा सान्निध्यं गुरुकुरु स्वाहा आवाहितो भव स्थापितो भव सन्निहितो भव सन्निहितो भव सम्मुखी भव अवगण्डिता भव सुप्रीता सुप्रसन्ना वरदा भव प्रसीद प्रचन्दनते देव नमस्कारं मुद्रां तस्य देवी सर्वजगन्माते यावत् सर्वचन्द्रावतारकं तावत् त्वं प्रतिभाबिम्बे स्पृशन्नती भवेत् इति विज्ञाप्य ओं श्री महावाराह्यम्बाजी नमः पुनरावाहयामि आसनार्थं पुष्पाणि समर्पयामि पाथारबन्धयोपाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि मृदुवर्गं समर्पयामि शुद्धोदकस्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि शकञ्चुवस्त्रं समर्पयामि पदभूषणमाङ्गल्यसूत्रं समर्पयामि नानाविधाभरणं समर्पयामि गन्धान्तायकामि हरिद्राकुङ्कुमं समर्पयामि पुष्पमालां समर्पयामि पुष्पैः सम्पूजयामि ॐ कामारिदेवीं कमलासनस्तां कामप्रदां कङ्कणभूषणां तां जाम्बवक्षेत्रविराजितां तां वाराहिदेवीं मनसा स्मरामि ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं श्रीमहावाराह्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं भद्राण्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं भद्रायै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वार्ताळ्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वरवक्त्रायै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं जिरुम्बिण्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं स्तम्भिन्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं विश्वायै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं जम्बिन्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं मोहिन्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं शुभायै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं रञ्जन्यै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं
ऐं वारुन्धिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वसिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं शक्ति नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं रोममयाजी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं स्वरशक्ति नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं खड्गिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं सूरन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं सूरन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं घोराजी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं सङ्खिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं गदिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं चक्रन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वज्रन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वासिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं अङ्कुशिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं शिवाली नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं साविन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं भवबन्धिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं जगताजी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं जगदाजिन्नी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ महोदराजी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं महाभीमाजी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं महाभीमाजी नमः ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं भैरवी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं ॐ चारुवासिन्नी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं पद्मिन्नी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं पाणिन्नी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं चौकराजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं कुशरण्ये नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं पराजिताजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं जयप्रदाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं जयाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं जैत्रण्ये नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं ऋगुहारी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं भयवर्जिताजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं अभयाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं मानिन्ये नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं गोत्रण्ये नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं किरीटिन्ये नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं तमुष्ट्रण्ये नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं रमाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं अक्षयाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं दाविन्ये नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वामाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं बकलाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वासवजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वसूजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वैदेही नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वीरसूरबालाजी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वरदाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं कृष्णवल्लभाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वन्दिताजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वसुदाजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वस्याजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वस्याजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं व्यत्तास्याजी नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं पञ्चन्ये नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं
पराश्रियै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं वसुन्धरायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं वीतिहोत्रायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं वीतराकायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं वीतराकायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ विहायस्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मदोत्करायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मन्यगर्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मनुरूपायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मनोजवायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मेधस्विन्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मध्यरतायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ मधुवायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मङ्गलाश्रियै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं अमरायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मायायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मादायै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मृडान्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मायायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं अखिलायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मृत्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ महादेव्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं महादेव्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं मोहहरयै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ धरण्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं दारिण्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं वेरुणकवित्र्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं धावन्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ध्यानपरायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ धनधान्यकराप्रदायै नमः ऐं क्लौं ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं समृद्धायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ सुभुजायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं रौद्र्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ राधायै नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ राधायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ रविप्रियायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं लक्ष्म्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं रञ्जन्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं रणपण्डितायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं सहस्राक्षायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं प्रदत्तायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ सर्वज्ञायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं शाङ्कर्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं ॐ सौरभ्यै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं सर्वसिद्धिप्रदायै नमः ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं श्रीमहावाराह्यै नमः।
क्लौं ऐं दोषनाशिनी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं व्याधिनाशिनी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं शत्रुनाशिनी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं विरक्तिनाशिनी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं पावनाशिनी नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं क्लौं ऐं अभीष्टप्रदायी नमः महावाराख्यम्भायै नमो नमः ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ ऐं ग्लौं ऐं नमो भगवती नमः ॐ वार्ताळी नमः ॐ वाराही नमः ॐ वराहंती नमः ॐ वन्देन्दिनी नमः वन्देरुन्दिनी नमः जुम्भे जुम्बिनी नमः मोहे मोहिनी नमः स्तम्भे स्तम्भिनी नमः सर्वदुष्टनिवारिणी नमः सर्वप्रदुष्टनिवारिणी नमः नमो शास्त्रविद्यायै नमः ॐ अशेषजनसेवितायै नमः आदिशेकार्यसिद्धिदायै नमः शत्रुवास्तम्भिनी नमः वाग्रासिनी नमः पञ्चमीरूपिणी नमः पञ्चमी सिद्धिदेवी नमः मणिमकुटभूषणायै नमः मणिमण्डपवासिनी नमः ॐ रक्तमाल्याम्बरायै नमः रक्तमांसप्रियायै नमः ॐ कपालहस्तवामायै नमः कपालीप्रियदंशिनी नमः ॐ स्वारूपाम्बिकायै नमः ॐ अश्वमुद्रदृष्टिदायै नमः ॐ दण्डिनी दक्षिणी गुणायै नमः ॐ दण्डनायै विद्यायै नमः ॐ नित्यानित्यवैभवायै नमः नित्यानित्यनिर्मलायै नमः नित्यानित्यसन्तोषिनी नमः ॐ ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराही वाराही वराहंति वराहंति अन्त्यन्तिनी नमः रुन्धे रुन्धिनी नमः जुम्भे जुम्बिनी नमः मोहे मोहिनी नमः स्तम्भे स्तम्भिनी नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाच्चित्तदुःखविभगतिनिपा स्तम्भनं गुरु शीघ्रं नश्यमयं ग्लौं तः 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 मिश्राय फट् ॐ लूं वाराही ॐ नत्तवेदपादुकां नमः ॐ ह्रीं नमो वाराही घोरे सुकुन्तः स्वाहा ॐ ऐं नमो भगवति महामदे महान्त्रेकरापूजक्षुभो श्रोत्रतिरस्करणं गुरुगुरुं प्राक् स्वाहा अङ्गोपङ्गप्रतिङ्गदेवदासीतमहावाराख्यम्बायै नमो नमः
Please take the Panchamuga Karpura Arati. शतमानं भवति सदायु पुरुषः सतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति श्रीर्वर्चस्वमायुष्यमारोग्यमाविता शोभामानं मदीयते धान्यं धनं वसुम्भवपुत्रलाभं सरसंवत्सरं दीर्घमायुः महावाराह्यम्बिका प्रसादफलसिद्धिरस्तु। Please take the Sri Mahavaragi Abhisheka Puja Prasada. Anything is pendant for Rajesh Kumar and family, Rajini and family, Suresh and family, Ramachandran and family, please take the prasada. So we successfully completed the Panchami special Sri Mahavaragi Abhisheka and Puja. We specially thanks our registered devotees who participated in this event and made more auspicious. Thanks for choosing us, thanks for watching, thanks for your participation.